पञ्चषष्टितमः सर्गः। ततः प्रस्रवणं शैलं ते गत्वा चित्रकाननं प्रणम्य शिरसा रामं लक्ष्मणं च महाबलं युवराजं पुरस्कृत्य सुग्रीवमभिवाद्य च प्रवृत्तिमथ सीतायाः प्रवक्तुमुपचक्रमुः। रावणान्तःपुरेरोधं राक्षसीभिश्च तर्जनं रामे समनुरागञ्च यश्चायं समयः कृतः एतदाख्यान्ति ते सर्वे हरयो रामसन्निधौ। वैदेहीमक्षतां श्रुत्वा रामस्तुत्तरमब्रवीत् क्व सीता वर्तते देवी कथं च मयि वर्तते एतन्मे सर्वमाख्यात वैदेहीं प्रति वानराः। रामस्य गदितं श्रुत्वा हरयो रामसन्निधौ चोदयन्ति हनूमन्तं सीतावृत्तान्तकोविदं श्रुत्वा तु वचनं तेषां हनुमान् मारुतात्मजः प्रणम्य शिरसा देव्यै सीतायै तां दिशं प्रति उवाच वाक्यं वाक्यज्ञः सीताया दर्शनं यथा समुद्रं लङ्घयित्वाहं शतयोजनमायतम् अगच्छं जानकीं सीतां मार्गमाणोदिदृक्षया तत्र लङ्केति नगरी रावणस्य दुरात्मनः दक्षिणस्य समुद्रस्य तीरे वसति दक्षिणे तत्र दृष्टा मया सीता रावणान्तःपुरे सति सन्न्यस्य त्वयि जीवन्ति रामा राममनोरथं दृष्टा मे राक्षसी मध्ये तर्ज्यमाना मुहुर्मुहुः राक्षसीभिर्विरूपाभिरक्षिता प्रमदावने दुःखमापद्यते देवी तथा दुःखोचिता सती रावणान्तःपुरे रुद्धा राक्षसीभिः सुरक्षिता एकवेणीधरा दीना त्वयि चिन्तापरायणा अधशय्या विवर्णाङ्गी पद्मिनीव हिमागमे रावणाद्विनिवृत्तार्था मर्तव्यकृतनिश्चया देवी कथञ्चित् काकुत्स्थ त्वन्मना मार्गिता मया इक्ष्वाकुवंशविख्यातिं शनैः कीर्तयता नघ सा मया नरशार्दूल विश्वासमुपपादिता ततः सम्भाषिता देवी सर्वमर्थं च दर्शिता रामसुग्रीवसख्यं च श्रुत्वा प्रीतिमुपागता नियतः समुदाचारो भक्तिश्चास्यास्तथा त्वयि एवं मया महाभागा दृष्टा जनकनन्दिनी उग्रेण तपसा युक्ता त्वद्भक्त्या पुरुषर्षभ अभिज्ञानं च मे दत्तं यथा वृत्तं तवान्तिके चित्रकूटे महाप्राज्ञ वायसम्प्रति राघव विज्ञाप्यश्च नरव्याघ्रो रामो वायुसुतत्वया अखिलेनेह यद्दृष्टमिति मामाह जानकी अयं चास्मै प्रदातव्यो यत्नात् सुपरिरक्षितः ब्रुवता वचनान्येवं सुग्रीवस्योपशृण्वतः एष चूडामणिः श्रीमान् मया सुपरिरक्षितः मनःशिलायास्तिलको गण्डपार्श्वे निवेशितः त्वया प्रनष्टे तिलके तं किल स्मर्तुमर्हसि एवं निर्यातितः श्रीमान् मया ते वारिसम्भवः एतं दृष्ट्वा प्रमोदिष्ये व्यसने त्वामिवानघ
जीवितं धारयिष्यामि मासं दशरथात्मज ऊर्ध्वं मासान्न जीवेयं रक्षसां वशमागता इति मामब्रवीत् सीता कृशाङ्गी धर्मचारिणी रावणान्तःपुरे रुद्धा मृगीवोत्फुल्ललोचना एतदेव मयाख्यातं सर्वं राघव यद्यथा सर्वथा सागरजले सन्तारः प्रविधीयताम् तौ जाताश्वासौ राजपुत्रौ विदित्वा तच्चाभिज्ञानं राघवाय प्रदाय देव्या चाख्यातं सर्वमेवानुपूर्व्याद्वाचा सम्पूर्णं वायुपुत्रः शशंस इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे पञ्चषष्टितमः सर्गः षट्षष्टितमः सर्गः एवमुक्तो हनुमता रामो दशरथात्मजः तं मणिं हृदये कृत्वा प्ररुरोध स लक्ष्मणः तं तु दृष्ट्वा मणिश्रेष्ठं राघवः शोककर्षितः नेत्राभ्यामश्रुपूर्णाभ्यां सुग्रीवमिदमब्रवीत् यथैव धेनुस्रवति स्नेहाद्वत्सस्य वत्सला तथा ममापि हृदयं मणिरत्नस्य दर्शनात् मणिरत्नमिदं दत्तं वैदेह्याश्वशुरेण मे वधूकाले यथा बद्धमधिकं मूर्ध्नि शोभते अयं हि जलसम्भूतो मणिः सज्जनपूजितः यज्ञे परमतुष्टेन दत्तः शक्रेण धीमता इमं दृष्ट्वा मणिश्रेष्ठं यथा तातस्य दर्शनम् अद्यास्म्यवगतः सौम्य वैदेहस्य तथा विभोः अयं हि शोभते तस्याः प्रियायामूर्ध्नि मे मणिः अद्यास्य दर्शनेनाहं प्राप्तान्तामिव चिन्तये किमाह सीता वैदेही ब्रूहि सौम्य पुनः पुनः पिपासुमिव तोयेन सिञ्चन्ति वाक्यवारिणा इतस्तु किं दुःखतरं यदिमं वारिसम्भवं मणिं पश्यामि सौमित्रे वैदेहीमागतां विना चिरञ्जीवति वैदेही यदि मा सन्धरिष्यते क्षणं सौम्य न जीवेयं विना तामसि ते क्षणां नय मामपि तन्देशं यत्र दृष्टा मम प्रिया न तिष्ठेयं क्षणमपि प्रवृत्तिमुपलभ्य च कथं सा मम शुश्रोणी भीरुभीरुः सती सदा भयावहानां घोराणां मध्ये तिष्ठति रक्षसां शारदस्तिमिरोन्मुक्तो नूनं चन्द्र इवाम्बुधैः आवृतं वदनं तस्य न विराजति राक्षसैः किमाह सीता हनुमंस्तत्त्वतः कथयाद्य मे एतेन खलु जीविष्ये भेषजेनातुरो यथा मधुरा मधुरालापा किमाह मम भामिनी मद्विहीना वरारोहा हनुमन् कथयस्व मे इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे षट्षष्टितमः सर्गः सप्तषष्टितमः सर्गः एवमुक्तस्तु हनुमान् राघवेण महात्मना सीताया भाषितं सर्वं न्यवेदयत राघवे इदमुक्तवती देवी जानकी पुरुषर्षभ
पूर्ववृत्तमभिज्ञानं चित्रकूटे यथा तथं सुखसुप्ता त्वया सार्धं जानकी पूर्वमुत्थिता वायसः सहसोत्पत्य विददारस्तनान्तरे पर्यायेण च सुप्तस्त्वं देव्यङ्के भरताग्रज पुनश्च किल पक्षी स देव्या जनयति व्यथां पुनः पुनरुपागम्य विददारभृशं किल ततस्त्वं बोधितस्तस्याः शोणितेन समुक्षितः वायसेन च तेनैव सततं बाध्यमानया बोधितः किल देव्या त्वं सुखसुप्तः परन्तप तां तु दृष्ट्वा महाबाहो दारिताञ्च स्तनान्तरे आशीविष इव क्रुद्धो निःश्वसन्नभ्यभाषथाः नखाग्रैः केन ते भीरो दारितन्तु स्तनान्तरं कः क्रीडति सरोषेण पञ्चवक्त्रेण भोगिना निरीक्षमाणः सहसा वायसं समवैक्षथाः नखैः सरुधिरैस्तीक्ष्णैस्तामेवाभिमुखं स्थितं सुतः किल सशक्रस्य वायसः पततां वरः धरान्तरचरः शीघ्रं पवनस्य गतौ समः ततस्तस्मिन् महाबाहो कोपसंवर्तिते क्षणः वायसे त्वं कृताः क्रूरां मतिं मतिमतां वर सदर्भं संस्तराद्गृह्य ब्रह्मास्त्रेण ह्ययोजयः सदीप्त इव कालाग्निर्जज्ज्वालाभिमुखः खगं क्षिप्तवांस्त्वं प्रदीप्तं हि दर्भन्तं वायसं प्रति ततस्तु वायसन्दीप्तः सदर्भोऽनुजगामः सपित्रा च परित्यक्तः सुरैश्च समहर्षिभिः त्रीन् लोकान् सम्परिक्रम्य त्रातारन्नाधिगच्छति पुनरेवागतस्त्रस्तस्त्वत्सकाशमरिन्दम सतन्निपतितं भूमौ शरण्यः शरणागतं वधार्हमपि काकुत्स्थ कृपया पर्यपालयः मोघमस्त्रन्न शक्यन्तु कर्तुमित्येव राघव भवांस्तस्याक्षिकाकस्य हिनस्ति स्म सदक्षिणं रामत्वान् स नमस्कृत्य राज्ञे दशरथाय च विसृष्टस्तु तदाकाक प्रतिपेदे स्वमालयम् एवमस्त्रविदान् श्रेष्ठः सत्त्ववान् शीलवानपि किमर्थमस्त्रं रक्षस्सु न योजयति राघवः न नागानापि गन्धर्वा नासुरा न मरुद्गणाः न च सर्वे रणे शक्ता रामं प्रति समासितुं तस्य वीर्यवतः कश्चिद्यद्यस्ति मयि सम्भ्रमः क्षिप्रं सुनिशितैर्बाणैर्हन्यतां युधि रावणः भ्रातुरादेशमाज्ञाय लक्ष्मणो वा परन्तपः स किमर्थं नरवरो न मां रक्षति राघवः शक्तौ तौ पुरुषव्याघ्रौ वाय्वग्निसमतेजसौ सुराणामपि दुर्धर्षौ किमर्थं मामुपेक्षतः ममैव दुष्कृतं किञ्चिन्महदस्ति न संशयः समर्थौ सहितौ यन्मां नावेक्षेते परन्तपौ वैदेह्यावचनं श्रुत्वा करुणं साश्रुभाषितं पुनरप्यहमार्यान्तामिदं वचनमब्रुवम् त्वच्छोकविमुखो रामो देवि सत्येन ते शपे रामे दुःखाभिभूते तु
लक्ष्मणः परितप्यते। कथञ्चिद्भवति दृष्टा न कालः परिशोचितुम्। अस्मिन् मुहूर्ते दुःखानामन्तं द्रक्ष्यसि भामिनी। तावुभौ नरशार्दूलौ राजपुत्रावनिन्दितौ। त्वद्दर्शनकृतोत्साहौ लङ्कां भस्मीकरिष्यतः। हत्वा च समरे रौद्रं रावणं सह बान्धवं। राघवस्त्वां वरारोहे स्वां पुरीं नयते ध्रुवम्। यत्तु रामो विजानीयादभिज्ञानमनिन्दिते। प्रीतिसञ्जननं तस्य प्रदातुं त्वमिहार्हसि। साभिवीक्ष्य दिशः सर्वा वेण्युद्ग्रथनमुत्तमं। मुक्त्वा वस्त्राद्ददौ मह्यं मणिमेतं महाबल। प्रतिगृह्य मणिं दिव्यं तव हेतोरघोद्वः। शिरसा तां प्रणम्यार्यामहमागमने त्वरे। गमने च कृतोत्साहमवेक्ष्य वरवर्णिनी। विवर्धमानं च हिमामुवाच जनकात्मजा। अश्रुपूर्णमुखी दीना बाष्पसन्दिग्धभाषिणी। ममोत्पतनसम्भ्रान्ता शोकवेगसमाहता। हनुमन्सिंहसङ्काशौ तावुभौ रामलक्ष्मणौ। सुग्रीवं च सहामात्यं सर्वान् ब्रूयाह्यनामयम्। यथा च स महाबाहुर्मां तारयति राघवः। अस्माद्दुःखाम्बुसंरोधात् त्वं समाधातुमर्हसि। इमं च तीव्रं मम शोकवेगं रक्षोभिरेभिः परिभर्त्सनं च। ब्रूयास्तु रामस्य गतः समीपं शिवश्च तेध्वास्तु हरिप्रवीर। एतत्तवार्या नृपराजसिंह सीतावचः प्राह विषादपूर्वम्। एतच्च बुद्ध्वा गदितं मया त्वं श्रद्धत्स्व सीतां कुशलां समग्राम्। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 67तमः सर्गः। 68तमः सर्गः। अथाहमुत्तरं देव्या पुनरुक्तः ससम्भ्रमं। तव स्नेहान्नरव्याघ्र सौहार्दादनुमान्य वै। एवं बहुविधं वाच्यो रामो दाशरथिस्त्वया। यथा मामाप्नुयाच्छीघ्रं हत्वा रावणमाहवे। यदि वा मन्यसे वीर वसैकाहमरिन्दम। कस्मिंश्चित् संवृते देशे विश्रान्तश्वो गमिष्यसि। मम चाप्यल्पभाग्यायाः सान्निध्यात्तव वानर। अस्य शोकविपाकस्य मुहूर्तं स्याद्विमोक्षणम्। गते हि त्वयि विक्रान्ते पुनरागमनाय वै। प्राणानामपि सन्देहो मम स्यान्नात्र संशयः। तवादर्शनजः शोको भूयो मां परितापयेत्। दुःखाद्दुःखपराभूतां दुर्गतां दुःखभागिनीम्। अयं च वीरसन्देहस्तिष्ठतीव ममाग्रतः। सुमहांस्त्वत्सहायेषु हरिवृक्षेषु हरीश्वर। कथं नु खलु दुष्पारं तरिष्यन्ति महोदधिं। तानि हरिवृक्षसैन्यानि तौ वानरवरात्मजौ। त्रयाणामेव भूतानां सागरस्यास्य लङ्घने। शक्तिः स्याद्वैनतेयस्य वायोर्वातववानघ। तदस्मिन् कार्यनिर्योगे
वीरैवन्दुरतिक्रमे किं पश्यसि समाधानं ब्रूहि कार्यविदां वर काममस्य त्वमेवैकः कार्यस्य परिसाधने पर्याप्तः परवीरघ्न यशस्यस्ते बलोदयः बलैः समग्रैर्यदि मां हत्वा रावणमाहवे विजयी स्वां पुरीं रामो नयेत्तत्स्याद्यशस्करं यथाहं तस्य वीरस्य वनादुपधिनाहृता रक्षसा तद्भयादेव तथा नार्हति राघवः बलैस्तु सङ्कुलां कृत्वा लङ्कां परबलार्दनः मान्नयेद्यदि काकुत्स्थस्तस्य सदृशं भवेत् तद्यथा तस्य विक्रान्तमनुरूपं महात्मनः भवत्याः वशूरस्य तथा त्वमुपपादय तदर्थोपहितं वाक्यं प्रश्रितं हेतुसंहितं निशम्याहं ततः शेषं वाक्यमुत्तरमब्रुवम् देवि हरिऋक्षसैन्यानामीश्वरः प्लवतां वरः सुग्रीवः सत्त्वसम्पन्नस्तवार्थे कृतनिश्चयः तस्य विक्रमसम्पन्नाः सत्त्ववन्तो महाबलाः मनःसङ्कल्पसम्पाता निदेशे हरय स्थिताः येषान्नोपरि नाधस्तान्नतिर्यक्सज्जते गतिः न च कर्मसु सीदन्ति महत्स्वमिततेजसः असकृत्तैर्महाभागैर्वानरैर्बलदर्पितैः प्रदक्षिणीकृता भूमिर्वायुमार्गानुसारिभिः मद्विशिष्टाश्च तुल्याश्च सन्ति तत्र वनौकसः मत्तः प्रत्यवरः कश्चिन्नास्ति सुग्रीवसन्निधौ अहं तावदिह प्राप्तः किं पुनस्ते महाबलाः न हि प्रकृष्टाः प्रेष्यन्ते हीतरे जनाः तदलं परितापेन देवि मन्युर्व्यपैतु ते एकोत्पातेन ते लङ्कामेष्यन्ति हरियूथपाः मम पृष्ठगतौ तौ च चन्द्रसूर्याविवोदितौ त्वत्सकाशं महाभागे नृसिंहावागमिष्यतः अरिघ्नं सिंहसङ्काशं क्षिप्रं द्रक्ष्यसि राघवं लक्ष्मणं च धनुष्पाणिं लङ्काद्वारमुपस्थितं नखदंष्ट्रायुधान् वीरान् सिंहशार्दूलविक्रमान् वानरान् वारणेन्द्राभान् क्षिप्रं द्रक्ष्यसि सङ्गतान् शैलाम्बुदनिकाशानां लङ्कामलयसानुषु नर्दतां कपिमुख्यानामचिराच्छ्रोष्यसि स्वनम् निवृत्तवनवासञ्च त्वया सार्धमरिन्दमम् अभिषिक्तमयोध्यायां क्षिप्रं द्रक्ष्यसि राघवम् ततो मया वाग्भिरदीनभाषिणा शिवाभिरिष्टाभिरभिप्रसादिता जगाम शान्तिं मम मैथिलात्मजा तवापि शोकेन तदाभिपीडिता। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 68तमः सर्गः। अथ श्रीरामपट्टाभिषेकः। शिरस्यञ्जलिमादाय कैकेय्यानन्दवर्धनः बभाषे भरतो ज्येष्ठं रामं सत्यपराक्रमं पूजिता मामिका माता दत्तं राज्यमिदं मम
तद्ददामि पुनस्तुभ्यं यथा त्वमददा मम धुरमेकाकिनान्यस्तामृषभेण बलीयसा किशोरवद्गुरुं भारं न वोढुमहमुत्सहे वारिवेगेन महता भिन्नः सेतुरिवक्षरन् दुर्बन्धनमिदं मन्ये राज्यच्छिद्रमसंवृतम् गतिं खर इवाश्वस्य हंसस्येव च वायसः नान्वेतुमुत्सहे राम तव मार्गमरिन्दम यथा चारोपितो वृक्षो जातश्चान्तर्निवेशने महाश्च सुदुरारोहो महास्कन्धः प्रशाखवान् शीर्येत पुष्पितो भूत्वा न फलानि प्रदर्शयन् तस्य नानुभवेदर्थं यस्य हेतोः सरोप्यते एषोपमा महाबाहो त्वदर्थं वेत्तुमर्हसि यद्यस्मान्मनुजेन्द्रत्वं भक्तान् भृत्यान्न शाधिः जगदद्याभिषिक्तं त्वामनुपश्यतु सर्वतः प्रतपन्तमिवादित्यं मध्याह्ने दीप्ततेजसम् तूर्यसङ्घातनिर्घोषैः काञ्चीनूपुरनिस्वनैः मधुरैर्गीतशब्दैश्च प्रतिबुध्यस्व राघव यावदावर्तते चक्रं यावती च वसुन्धरा तावत्त्वमिह सर्वस्य स्वामित्वमनुवर्तय भरतस्य वचः श्रुत्वा रामः परपुरञ्जयः तथेति प्रतिजग्राह निशसादासने शुभे ततः शत्रुघ्नवचनान्निपुणाश्मश्रुवर्धकाः सुखहस्ताः सुशीघ्राश्च राघवं पर्युपासत पूर्वं तु भरते स्नाते लक्ष्मणे च महाबले सुग्रीवे वानरेन्द्रे च राक्षसेन्द्रे विभीषणे विशोधितजटस्नातश्चित्रमाल्यानुलेपनः महार्हवसनो रामस्तस्थौ तत्र श्रियाज्वलन् प्रतिकर्म च रामस्य कारयामास वीर्यवान् लक्ष्मणस्य च लक्ष्मीवानिक्ष्वाकुकुलवर्धनः प्रतिकर्म च सीतायाः सर्वा दशरथस्त्रियः आत्मनैव तदा चक्रुर्मनस्विन्यो मनोहरम् ततो वानरपत्नीनां सर्वासामेव शोभनं चकारयत्नात् कौसल्या प्रहृष्टा पुत्रवत्सला ततः शत्रुघ्नवचनात् सुमन्त्रो नाम सारथिः योजयित्वाभिचक्राम रथं सर्वाङ्गशोभनम् अर्कमण्डलसङ्काशं दिव्यं दृष्ट्वा रथोत्तमम् आरुरोह महाबाहो रामः सत्यपराक्रमः सुग्रीवो हनुमांश्चैव महेन्द्रसदृशद्युति स्नातौ दिव्यनिभैर्वस्त्रैर्जग्मतुः शुभकुण्डलौ वराभरणसम्पन्ना ययुस्ताः शुभकुण्डलाः सुग्रीवपत्न्यः सीता च द्रष्टुन्नगरमुत्सुकाः अयोध्यायां तु सचिवा राज्ञो दशरथस्य ये पुरोहितं पुरस्कृत्य मन्त्रयामासुरर्थवत् अशोको विजयश्चैव सुमन्त्रश्चैव सङ्गताः मन्त्रयन् रामवृद्ध्यर्थं नगरस्य च सर्वमेवाभिषेकार्थं जयार्हस्य महात्मनः कर्तुमर्हथ रामस्य
यद्यन्मङ्गलपूर्वकम् इति ते मन्त्रिणः सर्वे सन्दिश्यतु पुरोहितं नगरान्निर्ययुस्तूर्णं रामदर्शनबुद्धयः हरियुक्तं सहस्राक्षो रथमिन्द्र इवानघः प्रययौ रथमास्थाय रामो नगरमुत्तमम् जग्राह भरतो रश्मीन् शत्रुघ्नश्छत्रमाददे लक्ष्मणो व्यजनन्तस्य मूर्ध्नि सम्पर्यवीजयत् श्वेतं च वालव्यजनं जग्राह पुरतस्थितः अपरं चन्द्रसङ्काशं राक्षसेन्द्रो विभीषणः ऋषिसङ्घैस्तदाकाशे देवैश्च समरुद्गणैः स्तूयमानस्य रामस्य शुश्रुवे मधुरध्वनिः ततः शत्रुञ्जयन्नाम कुञ्जरं पर्वतोपमम् आरुरोह महातेजाः सुग्रीवः प्लवगर्षभः नवनागसहस्राणि ययुरास्थाय वानराः मानुषं विग्रहं कृत्वा सर्वाभरणभूषिताः शङ्खशब्दप्रणादैश्च दुन्दुभीनाञ्च निस्वनैः प्रययौ पुरुषव्याघ्रस्तां पुरीं हर्म्यमालिनीं ददृशुस्ते समायान्तं राघवं सपुरःसरं विराजमानं वपुषा रथेनातिरथं तदा ते वर्धयित्वा काकुत्स्थं रामेण प्रतिनन्दिताः अनुजग्मुर्महात्मानं भ्रातृभिः परिवारितम् अमात्यैर्ब्राह्मणैश्चैव तथा प्रकृतिभिर्वृतः श्रिया विरुरुचे रामो नक्षत्रैरिव चन्द्रमाः सपुरोगामिभिस्तूर्यैस्तालस्वस्तिकपाणिभिः प्रव्याहरद्भिर्मुदितैर्मङ्गलानि ययौ वृतः अक्षतञ्जातरूपं च गावः कन्यास्तथा द्विजाः नरामोदकहस्ताश्च रामस्य पुरतो ययुः सख्यं च रामः सुग्रीवे प्रभावं चानिलात्मजे वानराणां च तत्कर्म राक्षसानां च तद्बलं श्रुत्वा तु विस्मयं जग्मुरयोध्यापुरवासिनः विभीषणस्य संयोगमाचचक्षेथ मन्त्रिणां द्युतिमाने तदाख्याय रामो वानरसंवृतः हृष्टपुष्टजनाकीर्णामयोध्यां प्रविवेशः ततो ह्यभ्युच्छ्रयन् पौराः पताकास्ते गृहे गृहे ऐक्ष्वाकाध्युषितं रम्यमाससादपितुर्गृहम् अथाब्रवीद्राजपुत्रो भरतं धर्मिणां वरम् अर्थोपहितया वाचा मधुरं रघुनन्दनः पितुर्भवनमासाद्य प्रविश्य च महात्मनः कौसल्यां च सुमित्रां च कैकेयीं चाभ्यवादयत् तच्च मद्भवनं श्रेष्ठं साशोकवनिकं महत् मुक्तावैडूर्यसङ्कीर्णं सुग्रीवस्य निवेदय तस्य तद्वचनं श्रुत्वा भरतः सत्यविक्रमः हस्ते गृहीत्वा सुग्रीवं प्रविवेशतमालयम् ततस्तैलप्रदीपांश्च पर्यङ्कास्तरणानि च गृहीत्वा विविशुः क्षिप्रं शत्रुघ्नेन प्रचोदिताः उवाच च महातेजाः सुग्रीवं राघवानुजः अभिषेकाय रामस्य दूतानाज्ञापय प्रभो
सौवर्णान् वानरेन्द्राणां चतुर्णां चतुरो घटान् ददौ क्षिप्रं स सुग्रीवः सर्वरत्नविभूषितान् यथा प्रत्यूषसमये चतुर्णां सागराम्भसां पूर्णैर्घटैः प्रतीक्षध्वं तथा कुरुत वानराः एवमुक्ता महात्मानो वानरावारणोपमाः उत्पेतुर्गगनं शीघ्रं गरुडा इव शीघ्रगाः जाम्बवांश्च हनूमांश्च वेगदर्शी च वानरः ऋषभश्चैव कलशान् जलपूर्णानथानयन् नदीशतानां पञ्चानां जले कुम्भैरुपाहरन् पूर्वात् समुद्रात् कलशं जलपूर्णमथानयत् सुषेणः सत्त्वसम्पन्नः सर्वरत्नविभूषितम् ऋषभो दक्षिणात् तूर्णं समुद्राज्जलमाहरत् रक्तचन्दनकर्पूरैः संवृतं काञ्चनं घटं गवयः पश्चिमात् तोयमाजहारमहार्णवात् रत्नकुम्भेन महता शीतं मारुतविक्रमः उत्तराच्च जलं शीघ्रं गरुडानिलविक्रमः आजहार स धर्मात्मा नलः सर्वगुणान्वितः ततस्तैर्वानरश्रेष्ठैरानीतं प्रेक्ष्य तज्जलम् अभिषेकाय रामस्य शत्रुघ्नः सचिवैः सह पुरोहिताय श्रेष्ठाय सुहृद्भ्यश्चन्यवेदयत् ततः स प्रयतो वृद्धो वसिष्ठो ब्राह्मणैः सह रामं रत्नमये पीठे सहसीतन्यवेशयत् वसिष्ठो वामदेवश्च जाबालिरथकाश्यपः कात्यायनः सुयज्ञश्च गौतमो विजयस्तथा अभ्यषिञ्चन्नरव्याघ्रं प्रसन्नेन सुगन्धिना सलिलेन सहस्राक्षं वसवो वासवं यथा ऋत्विग्भिर्ब्राह्मणैः पूर्वं कन्याभिर्मन्त्रिभिस्तथा योधैश्चैवाभ्यषिञ्चन्स्ते सम्प्रहृष्टाः सनैगमैः सर्वौषधिरसैर्दिव्यैर्दैवतैर्नभसि स्थितैः चतुर्भिर्लोकपालैश्च सर्वैर्देवैश्च सङ्गतैः ब्रह्मणा निर्मितं पूर्वं किरीटं रत्नशोभितम् अभिषिक्तः पुरा येन मनुस्तन्दीप्ततेजसम् तस्यान्ववाये राजानः क्रमाद्येनाभिषेचिताः सभायां हेमक्लुप्तायां शोभितायां महाधनैः रत्नैर्नानाविधैश्चैव चित्रितायां सुशोभनैः नानारत्नमये पीठे कल्पयित्वा यथाविधि किरीटेन ततः पश्चाद्वसिष्ठेन महात्मना ऋत्विग्भिर्भूषणैश्चैव समयोक्षतराघवः छत्रं तस्य च जग्राह शत्रुघ्नः पाण्डुरं शुभं श्वेतं च वालव्यजनं सुग्रीवो वानरेश्वरः अपरं चन्द्रसङ्काशं राक्षसेन्द्रो विभीषणः मालाञ्ज्वलन्तीं वपुषा काञ्चनीं शतपुष्करां राघवाय ददौ वायुर्वासवेन प्रचोदितः सर्वरत्नसमायुक्तं मणिरत्नविभूषितं मुक्ताहारं नरेन्द्राय ददौ शक्रप्रचोदितः
प्रजगुर्देवगन्धर्वा ननृतश्चाप्सरो गणाः अभिषेके तदर्हस्य तदा रामस्य धीमतः भूमिः सस्यवती चैव फलवन्तश्च पादपाः गन्धवन्ति च पुष्पाणि बभूवुर्राघवोत्सवे सहस्रशतमश्वानां धेनूनां च गवान् तथा ददौ शतं वृषान् पूर्वं द्विजेभ्यो मनुजर्षभः 30 कोटिर्हिरण्यस्य ब्राह्मणेभ्यो ददौ पुनः नानाभरणवस्त्राणि महार्हाणि च राघवः अर्करश्मिप्रतीकाशां काञ्चनीं मणिविग्रहां सुग्रीवाय स्रजन् दिव्यां प्रायच्छन्मनुजर्षभः वैडूर्यमणिचित्रे च वज्ररत्नविभूषिते वालिपुत्राय धृतिमानङ्गदायाङ्गदे ददौ मणिप्रवरजुष्टं च मुक्ताहारमनुत्तमं सीतायै प्रददौ रामश्चन्द्ररश्मिसमप्रभम् अरजे वाससि दिव्ये शुभान्याभरणानि च अवेक्षमाणा वैदेही प्रददौ वायुसूनवे अवमुच्यात्मनः कण्ठाद्धारं जनकनन्दिनी अवैक्षत हरीन् सर्वान् भर्तारं च मुहुर्मुहुः तामिङ्गितज्ञः सम्प्रेक्ष्य बभाषे जनकात्मजां प्रदेहि सुभगे हारं यस्य तुष्टासि भामिनी तेजोधृतिर्यशो दाक्ष्यं सामर्थ्यं विनयो नयः पौरुषं विक्रमो बुद्धिर्यस्मिन्नेतानि सर्वशः ददौ सा वायुपुत्राय तं हारमसिते क्षणा हनुमान्तेन हारेण शुशुभे वानरर्षभः चन्द्रांशुचयगौरेण श्वेताभ्रेण यथाचलः सर्वे वानरवृद्धाश्च ये चान्ये वानरोत्तमाः वासोभिर्भूषणैश्चैव यथार्हं प्रतिपूजिताः ततो द्विविधमैन्दाभ्यां नीलाय च परन्तपः सर्वान् कामगुणान् वीक्ष्य प्रददौ वसुधाधिपः विभीषणोऽथ सुग्रीवो हनुमान् जाम्बवांस्तथा सर्ववानरवृद्धाश्च रामेणाक्लिष्टकर्मणा यथार्हं पूजिताः सर्वे कामैर्रत्नैश्च पुष्कलैः प्रहृष्टमनसः सर्वे जग्मुरेव यथागतम् नत्वा सर्वे महात्मानं ततस्ते प्लवगर्षभाः विसृष्टाः पार्थिवेन्द्रेण किष्किन्धान् समुपागमन् सुग्रीवो वानरश्रेष्ठो दृष्ट्वा रामाभिषेचनं पूजितश्चैव रामेण किष्किन्धां प्राविशत्पुरीम् विभीषणोऽपि धर्मात्मा सहतैर्नैरृतर्षभैः लब्ध्वा कुलधनं राजा लङ्कां प्रायाद्महायशाः सराज्यमखिलं शासन्निहतारिर्महायशाः राघवः परमोदारः शशास परया मुदा उवाच लक्ष्मणं रामो धर्मज्ञं धर्मवत्सलः आतिष्ठ धर्मज्ञमया सहेमां गां पूर्वराजाध्युषितां बलेन तुल्यं मया त्वं पितृभिर्धृताय तां यौवराज्ये धुरमुद्वहस्व
सर्वात्मना पर्यनुनीयमानो यदा न सौमित्रिरुपैति योगं नियुज्यमानोऽपि च यौवराज्ये ततोऽभ्यषिञ्चद्भरतं महात्मा पौण्डरीकाश्वमेधाभ्यां वाजपेयेन चासकृत् अन्यैश्च विविधैर्यज्ञैरयजत्पार्थिवर्षभः राज्यं 10,000 प्राप्य वर्षाणि राघवः शताश्वमेधानाजह्रे सदश्वान् भूरि दक्षिणान् आजानुलम्बिबाहुश्च महास्कन्धः प्रतापवान् लक्ष्मणानुचरो रामः पृथिवीमन्वपालयत् राघवश्चापि धर्मात्मा प्राप्य राज्यमनुत्तमम् ईजे बहुविधैर्यज्ञैः ससुहृज्ञातिबान्धवः न पर्यदेवन् विधवा न च व्यालकृतं भयं न व्याधिजं भयं वापि रामे राज्यं प्रशासति निर्दस्युरभवल्लोको नानर्थः कञ्चिदस्पृशत् न च स्म वृद्धा बालानां प्रेतकार्याणि कुर्वते सर्वं मुदितमेवासीत् सर्वो धर्मपरोऽभवत् राममेवानुपश्यन्तो नाभ्यहिंसन् परस्परम् आसन् वर्षसहस्राणि तथा पुत्रसहस्रिणः निरामया विशोकाश्च रामे राज्यं प्रशासति रामो रामो राम इति प्रजानामभवन् कथाः रामभूतं जगदभूद्रामे राज्यं प्रशासति नित्यपुष्पा नित्यफलास्तरवस्कन्धविस्तृताः कालवर्षी च पर्जन्यः सुखस्पर्शश्च मारुतः ब्राह्मणाः क्षत्रिया वैश्याः शूद्रा लोभविवर्जिताः स्वकर्मसु प्रवर्तन्ते तुष्टा स्वैरेव कर्मभिः आसन् प्रजाधर्मरता रामे शासति नानृताः सर्वे लक्षणसम्पन्नाः सर्वे धर्मपरायणाः 10 वर्षसहस्राणि 10 वर्षशतानि च भ्रातृभिः सहितः श्रीमान् रामो राज्यमकारयत् अथ फलश्रुतिः धन्यं यशस्यमायुष्यं राज्ञां च विजयावहम् आदिकाव्यमिदं त्वार्षं पुरा वाल्मीकिना कृतं यः पठेच्छृणुयाल्लोके नरः पापाद्विमुच्यते पुत्रकामस्तु पुत्रान् वै धनकामो धनानि च लभते मनुजो लोके श्रुत्वा रामाभिषेचनम् महीं विजयते राजा रिपुंश्चाप्यधितिष्ठति राघवेण यथा माता सुमित्रा लक्ष्मणेन च भरतेनेव कैकेयी जीवपुत्रास्तथा स्त्रियः भविष्यन्ति सदानन्दाः पुत्रपौत्रसमन्विताः श्रुत्वा रामायणमिदं दीर्घमायुश्च विन्दति रामस्य विजयं चैव सर्वमक्लिष्टकर्मणः शृणोति य इदं काव्यमार्षं वाल्मीकिना कृतं श्रद्दधानो जितक्रोधो दुर्गाण्यतितरत्यसौ समागमं प्रवासान्ते लभते चापि बान्धवैः शृण्वन्ति य इदं काव्यं पुरा वाल्मीकिना कृतम् प्रार्थितांश्च वरान् सर्वान् प्राप्नुयादिह राघवात् श्रवणेन सुराः सर्वे
प्रीयन्ते सम्प्रशृण्वताम्। विनायकाश्च शाम्यन्ति गृहे तिष्ठन्ति यस्य वै विजयेतमहीं राजा प्रवासी स्वस्तिमान् भवेत्। स्त्रियो रजस्वलाः श्रुत्वा पुत्रान् सूयुरनुत्तमान् पूजयंश्च पठंश्चेममितिहासं पुरातनं सर्वपापात् प्रमुच्येत दीर्घमायुरवाप्नुयात्। प्रणम्य शिरसा नित्यं श्रोतव्यं क्षत्रियैर्द्विजात् ऐश्वर्यं पुत्रलाभश्च भविष्यति न संशयः। रामायणमिदं कृत्स्नं शृण्वतः पठतः सदा प्रीयते सततं रामः स हि विष्णुः सनातनः। आदिदेवो महाबाहुर्हरिर्नारायणः प्रभुः साक्षाद् रामो रघुश्रेष्ठः शेषो लक्ष्मण उच्यते। एवमेतत्पुरावृत्तमाख्यानं भद्रमस्तु वः प्रव्याहरत विस्रब्धं बलं विष्णोः प्रवर्धताम्। देवाश्च सर्वे तुष्यन्ति ग्रहणाच्छ्रवणात् तथा रामायणस्य श्रवणात् तुष्यन्ति पितरस्तथा। भक्त्या रामस्य ये चेमां संहितां ऋषिणा कृतां लेखयन्तीह च नरास्तेषां वासस्त्रिविष्टपे। कुटुम्बवृद्धिं धनधान्यवृद्धिं स्त्रियश्च मुख्याः सुखमुत्तमं च श्रुत्वा शुभं काव्यमिदं महार्थं प्राप्नोति सर्वां भुवि चार्थसिद्धिम्। आयुष्यमारोग्यकरं यशस्यं सौभ्रातृकं बुद्धिकरं सुखं च श्रोतव्यमेतन्नियमेन सद्भिराख्यानमोजस्करमृद्धिकामैः। इत्यार्षे श्रीमद् रामायणे युद्धकाण्डे 28अधिकशततमः सर्गः। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने।